prepared? Well prepared. Did you see? Did Yeah, you I saw see the video. yesterday's video you saw? Yeah, and I was just seeing it before coming. Hmm. Okay, let us start the third pada. Bruhi निश्चितं ब्रूहितं मे शिष्यस्ते tanme. Did you say tamme or tanme? तन्मे तं ब्रूहि तन्मे शिष्यस्ते Tanme. Bruhi tanme. ब्रूहि तन्मे Hmm. शिष्यस्ते हौषाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् Hit यत् prapahit. It should happen, no? Dvitva. पश्यामि ममापनुद्यात् यच्छोकमुच्छोषणम् Vinasha. विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्धवन्त इमे देहाः नित्य Agama. आगमापायिनो नित्याः तांस्तु तिक्षस्व भारत यौ हि न व्यथयन्त्येते पुरुष Bhavishyamaha. भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमा Vakyam. विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच Bahupalyam. कुतस्तक्वोत्तिष्ठ परन्दप अर्जुन उवाच कथं भीष्ममहौ सङ्ख्ये Yotsyami. योत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महान् Haiva. हैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः Divishamaha. विश्रामः देवस्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः Bhumavasa. Can you repeat that? Bhumavasa. I- Bhuma. Bhumavasa. Patna. Vruddham. Oh, सपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषि Govindam. गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच Madhye. मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच Yathasun. न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासम् Anashino. अनाशिनो प्रमेयस्य तस्माद्युद्धस्व भारत जयेन वेति हन्तारम् Drishtontaha. दृष्टोऽन्तः स्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन Dhiram. can Dhi. Dhiram. धीरस्तत्र न मुह्यते No, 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 not dhiraha. Not dhiraha. Dhiram. Sukham dhiram. सुखदुःखसुखं धीरं सो Samadukha. Samadukha. समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः Puranaha. पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ह्येनं Partha. पार्थ सङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि one more part. Pretayantya. This is two part. One more क्लैब्यं मास्मगमः पार्थ Ah, very good, very good. Awesome. द्रौ हृदय दौर्बल्यं Hmm. त्यक्तुष्टकरं Kledayanti. क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् Viditvainam. अक्लेद्वैनं नानुशोचितुमर्हसि Awesome. Awesome. Well done, no? Every slok we did. Everything you know. Wow. Good. So tomorrow we are going to jumble up everything. One, two, three, four. All the padas together. Final practice. Did you get to know Saturday or Sunday? Saturday Saturday what time? 10:15 in the morning. Morning.
10? Oh, so we have no chance in the morning to do. Doesn't matter. So tomorrow we will do one full grind. Okay, complete. Well done. Well done. Everything is thorough. All the best. Watch this video as well. See where you have paused and look it up in the book. Then it will be easy. Okay. Hari Om, darling. Thank you. My pleasure. Hari Thank Om. you. Hari Om. Hari Om, Varshaji. Thank you. Hari Om. Thank you.